జై శ్రీమన్నారాయణ. శివాయ గురవే నమః. నేను మీ వాణి సత్యాన్ని. ఈరోజు ఆదిశంకరాచార్యుల వారి జయంతి సందర్భంగా రెండు మాటలు మాట్లాడుకుందాము. శృతి స్మృతి పురాణానాం ఆలయం కరుణాలయం నమామి భగవత్పాద శంకరం లోకశంకరం సదాశివసమారంభాం శంకరాచార్యమధ్యమాం అస్మదాచార్యపర్యంతాం వందే గురుపరంపరాం. అపర కైలాస శంకరులు, జగద్గురువులు ఆదిశంకర భగవత్పాదాచార్యుల వారు ఎవరు అంటే ఎవరో కాదు, సాక్షాత్తు ఆ కైలాస శంకరుడే. మన సనాతన ధర్మం కంప్లీట్గా కనుమరుగవుతున్న సమయంలో ఆ కైలాసం నుంచి ఆ శంకరుడే ఆదిశంకరాచార్యుల వారుగా అవతరించారని అందరూ భావిస్తారు. ఆయన మన సనాతన ధర్మంలో ఎన్నో మధురమైన ఆణిముత్యాలైనటువంటి స్తోత్రాలు రచించారు. దానిలో కనకధార, అర్ధనారీశ్వర, మీనాక్షి పంచరత్నం, మూక పంచశతి, భజ గోవిందం, సౌందర్యలహరి, శివానందలహరి ఇలా చెప్పుకుంటూ పోతే ఎన్నెన్నో మరెన్నో శ్లోకాలు ఆయన రచించారు. ఆయన రచించిన శ్లోకాలన్నీ కూడా అద్భుతమని చెప్పుకోవాలి. వాటిల్లో ముఖ్యంగా సౌందర్యలహరి. సౌందర్యలహరి అంటేనే అమ్మతనం, అంటే ఆ సౌందర్యలహరి అమ్మతనాన్ని వర్ణించే ఆనంద తరంగాలు. ఇలా ఎన్నో అద్భుతమైన వర్ణనలతో ఎన్నో స్తోత్రాలు ఆయన మనకి అందించారు. సౌందర్యలహరి చూస్తే ఇలా స్టార్ట్ చేస్తారు. శివశక్త్యా యుక్తో యది భవతి శక్తః ప్రభవితుం నచేదేవం దేవో న ఖలు కుశలస్పందితుమపి అతస్త్వామారాధ్యాం హరిహర విరించ్యాదిభిరపి ప్రణంతుం స్తోతుం వా కథమకృత పుణ్యః ప్రభవతి. ఎంతో అందంగా రచించారండి. అలాగే కనకధార చూస్తే కనుక ఫస్ట్ శ్లోకం అంగం హరేహ పులకభూషణ మాశ్రయంతి భృంగాంగనేవ ముకులాభరణంతమాలం అంగీకృతాఖిల విభూతిరపాంగలీలా మాంగళ్యదాస్తు మమ మంగళ దేవతాయ. అలాంటి సుమధురమైన ఆణిముత్యాలను మా విష్ణు పరివార్ తరఫున మీకు అందించాలని ఒక చిన్న ప్రయత్నం మేము చేస్తున్నాము. ఏమైనా తెలియక తప్పులు చేస్తే పెద్ద మనసుతో మమ్మల్ని క్షమించి ఆశీర్వదిస్తారని భావిస్తూ మేము ముందుకు వస్తున్నాము. ఈ వీడియో నచ్చినట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి, అలాగే లైక్ చేయండి, షేర్ చేయండి. ఉంటాను మరి. శ్రీ మహాగణేశ పంచరత్నం. ముదాకరాత్తమోదకం సదా విముక్తి సాధకం కళాధరావతంసకం విలాసి లోకరక్షకం అనాయకైకనాయకం వినాశితే భదైత్యకం నతాశుభాసునాశకం నమామి తం వినాయకం నతేతరాతిభీకరం నవోదితార్కభాస్వరం నమత్సురారినిచరం నతాధికాపదుద్ధరం సురేశ్వరం నిధీశ్వరం గజేశ్వరం గణేశ్వరం మహేశ్వరం తమాశ్రయే పరాత్పరం నిరంతరం సమస్తలోకశంకరం నిరస్తదైత్యకుంజరం దరే తరోదరం వరం వరే భవక్రమక్షరం కృపాకరం క్షమాకరం ముదాకరం యశస్కరం మనస్కరం నమస్కృతాం నమస్కరోమి భాస్వరం అకించనాతిమార్జనం చిరంతనోక్తిభాజనం పురారి పూర్వనందనం సురారి గర్వచర్వణం ప్రపంచనాశభీషణం ధనంజయాది భూషణం కపోలదానవారణం భజే పురాణవారణం. नितान्तकान्ति दन्तकान्तिमन्तकान्तिकात्मजम् अचिन्त्य रूपमन्तहीनमन्तराय कृन्तनम् रुदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। महागणेश पञ्चरत्नमादरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम्। आरोगतामदोषतां सुसाहितिं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। శ్రీ ఆదిశంకరాచార్య కృతం మీనాక్షి పంచరత్నం. ఉద్యద్భాను సహస్రకోటి సదృశాం కేయూరహారోజ్వలాం బింబోష్ఠీం స్మితదంత పంక్తిరుచిరాం పీతాంబరాలంకృతాం విష్ణు బ్రహ్మ సురేంద్ర సేవిత పదాం తత్వస్వరూపాం శివాం మీనాక్షీం ప్రణతోస్మి సంతతమహం కారుణ్యవారాం నిధిం. ముక్తాహారలసత్కిరీటరుచిరాం పూర్ణేందువక్త్రప్రభాం శింజన్నోపురకింకిణీమణిధరాం పద్మప్రభాభాసురాం సర్వాభీష్టఫలప్రదాం గిరిసుతాం వాణీరమాసేవితాం మీనాక్షీం ప్రణతోస్మి సంతతమహం కారుణ్యవారాం నిధిం. శ్రీవిద్యాం శివవామభాగనిలయాం హ్రీంకారమంత్రోజ్వలాం శ్రీచక్రాంకితబిందుమధ్యవసతిం శ్రీమత్సభానాయికాం శ్రీమత్షణ్ముఖవిఘ్నరాజజననీం శ్రీమజ్జగన్మోహినీం మీనాక్షీం ప్రణతోస్మి సంతతమహం కారుణ్యవారాం నిధిం. శ్రీమత్సుందరనాయికాం భయహరాం జ్ఞానప్రదాం నిర్మలాం శ్యామాభాం కమలాసనార్చితపదాం నారాయణస్యానుజాం వీణా వేణుమృదంగవాద్యరసికాం నానావిధామంబికాం మీనాక్షీం ప్రణతోస్మి సంతతమహం కారుణ్యవారాం నిధిం. నానాయోగి మునీంద్ర హృత్సు వసతిం నానార్థ సిద్ధిప్రదాం నానా పుష్ప విరాజితాంఘ్రియుగలాం నారాయణేనార్చితాం నాద బ్రహ్మమయీం పరాత్పరతరాం నానార్థ తత్వాత్మికాం మీనాక్షీం ప్రణతోస్మి సంతతమహం కారుణ్యవారాం నిధిం. ఇతి శ్రీమచ్చంకరాచార్యకృతం మీనాక్షీ పంచరత్నం సంపూర్ణం. అర్ధనారీశ్వర స్తోత్రం. చాంపేయ గౌరార్థ శరీరకాయై కర్పూర గౌరార్థ శరీరకాయ ధమ్మిల్లకాయై చ జటాధరాయ నమః శివాయై చ నమః శివాయ. కస్తూరికా కుంకుమ చర్చితాయై చితారజ పుంజ విచర్చితాయ కృతస్మరాయై వికృతస్మరాయ నమః శివాయై చ నమః శివాయ. జనత్క్వణ కంకణ నూపురాయై పాదాబ్జరాజత్ ఫణినూపురాయ हेमाङ्गदायै भुजगाङ्गदाय नमः शिवायै च नमः शिवाय। विशालनीलोत्पललोचनायै विकासि पङ्केरुहलोचनाय समीक्षणायै विषमेक्षणाय नमः शिवायै च नमः शिवाय। मन्दारमाला कलितालकायै कपालमालाङ्कितकन्धराय दिव्याम्बरायै च दिगम्बराय नमः शिवायै च नमः शिवाय। अम्भोदर श्यामलकुन्तलायै तडिप्रभाताम्रजटाधराय निनीश्वरायै निखिलेश्वराय नमः शिवायै च नमः शिवाय। प्रपञ्चसृष्ट्युन्मुखलास्यकायै समस्तसंहारकताण्डवाय जगज्जनन्यै जगदेकपित्रे नमः शिवायै च नमः शिवाय। प्रदीप्तरत्नोज्ज्वलकुण्डलायै स्फुरन्महापन्नगभूषणाय शिवान्वितायै च शिवान्विताय नमः शिवायै च नमः शिवाय। एतत् पठेदष्टकमिष्टदं यो भक्त्या सामान्यो भुवि दीर्घजीवी प्राप्नोति सौभाग्यमनन्तकालं भूयात् सदा तस्य समस्तसिद्धिः। इति श्रीमत्परमहंस परिव्राजकाचार्यस्य श्री गोविंद भगवत् पूज्य पादशिष्यस्य श्रीमत् शंकर भगवता कृतौ अर्धनारीश्वर स्तोत्रं सम्पूर्णम्। श्रीराम भुजंग प्रयात स्तोत्रम्। विशुद्धं परं सच्चिदानन्दरूपं गुणाधारमाधारहीनं वरेण्यं महान्तं विभान्तं गुहान्तं गुणान्तं सुखान्तं स्वयं धाम रामं प्रपद्ये। शिवं नित्यमेकं विभुं तारकाख्यं सुखाकारमाकारशून्यं सुमान्यं महेशं कलेशं सुरेशं परेशं नरेशं निरीशं महिषं प्रपद्ये। यदा वर्णयत्कर्णमूलेऽन्तकाले शिवो राम रामेति रामेति काश्याम् तदेकं परं तारका ब्रह्मरूपं भजेहं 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 भजेहं। महारत्नपीठे शुभे कल्पमूले सुखासीनमादित्यकोटिप्रकाशम् सदा जानकी लक्ष्मणोपेतमेकं सदा रामचन्द्रं भजेहं भजेहं। क्वणद्रत्नमञ्जीरपादारविन्दं लसन्मेखलाचारुपीताम्बराक्षं महारत्नहारो लसत्कौस्तुभाङ्गं नदच्चञ्चरी मञ्जरी लोलमालम्। श्री आदि शंकराचार्य विरचितं श्री दक्षिणामूर्ति स्तोत्रम्। विश्वं दर्पण दृश्यमान नगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया यस्साक्षात् कुरुते प्रबोध समये स्वात्मानमेवाद्वयम् तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। बीजस्यान्तरिवाङ्कुरो जगदिदं प्राग्निर्विकल्पं पुनः मायाकल्पितदेशकालकलना वैचित्र्यचित्रीकृतं मायावी विजृम्भयत्यपि महायोगी वयस्वेच्छया तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। यस्यैव स्फुरणं सदात्मकमसत्कल्पार्थकं भासते साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान् यः साक्षात्करणात् भवेन्न पुनरावृद्धिर्भवाम्भोनिधौ तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। नानाचित्रघटोत्तरस्थितमहादीपप्रभाभास्वरं ज्ञानं यस्य तु चक्षुरादिकरणद् द्वारा बहिस्पन्दते जानामीति तमेव भान्तमनुबाध्येतत् समस्तं जगत् तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। देहं प्राणमपीन्द्रियाण्यपि चलां बुद्धिं च शून्यं विदुः स्त्रीबालान्धजटोपमास्त्वहमिति भ्रान्ता भृशं वादिनः मायाशक्तिविलासकल्पितमहाव्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। राहुग्रस्तदिवाकरेन्दुसदृशो माया समाच्छादनात् सन्मात्रः करणोपसंहरणतो यो भूसुषुप्तः पुमान् प्रागस्वप्समिति प्रबोधसमये यत्प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। बाल्यादिष्वपि जाग्रदादिषु तथा सर्वास्वस्थास्वपि व्यावृत्तास्वनुवर्तमानमहमिद्यन्तस्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजतां यो मुद्रया भद्रया तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। विश्वं पश्यति कार्यकारणतया स्वस्वामि सम्बन्धतः शिष्याचार्यतया तथैव पितृपुत्राध्यात्मना भेदतः स्वप्ने जाग्रति माय एष पुरुषो माया परिभ्रामितः तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। भूरं भास्य नलो निलोम्बरमहर्नाथो हिमांसुः पुमान् विद्या भाति चराचरात्मकमिदं यस्यैव मूर्त्यष्टकं नान्यत् किञ्चन विद्यते विमृशतां यस्मात् परस्मात् विभोः तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। सर्वात्वत्वमिति स्फुटीकृतमिदं यस्मादमुस्मिन् स्तवे तेनास्य श्रवणात् तदर्थमननाध्यानाच्च सङ्कीर्तनात् सर्वात्मत्वमहाविभूतिसहितं स्यादीश्वरत्वं स्वतः सिद्ध्येतत् पुनरष्टधा परिणतं चैश्वर्यमव्याहतम् सिद्ध्येतत् पुनरष्टधा परिणतं चैश्वर्यमव्याहतम् सिद्ध्येतत् पुनरष्टधा परिणतं चैश्वर्यमव्याहतम्। इति श्री आदिशंकराचार्य विरचित श्री दक्षिणामूर्ति अष्टकं संपूर्णम्। श्री आदिशंकराचार्य विरचित श्री शिव पंचाक्षर नक्षत्रमाला स्तोत्रम्। श्रीमदात्मने गुणैकसिन्धवे नमः शिवाय। धामलेशधूतकोकबन्धवे नमः शिवाय। नामशेषितानमद्भवान्धवे नमः शिवाय। पामरेतरप्रधानबन्धवे नमः शिवाय। कालभीतविप्रबालभालते नमः शिवाय। शूलभिन्नदुष्टदक्षफालते नमः शिवाय। मूलकारणाय कालकालते नमः शिवाय। पालयाधुना दयालवालते नमः शिवाय। इष्टवस्तुमुख्यदानहेतवे नमः शिवाय। दुष्टदैत्यवंशधूमकेतवे नमः शिवाय। सृष्टिरक्षणाय धर्मसेतवे नमः शिवाय। अष्टमूर्तये वृषेन्द्रकेतवे नमः शिवाय। आपदद्रिभेदटङ्कहस्तते नमः शिवाय। पापहारि दिव्यसिन्धुमस्तते नमः शिवाय। पापदारिणे लसन्नमस्तते नमः शिवाय। शापदोषखण्डनप्रशस्तते नमः शिवाय। व्योमकेश दिव्यभव्यरूपते नमः शिवाय। हेममेदिनीधरेन्द्रचापते नमः शिवाय। नाममात्रदग्धसर्वपापते नमः शिवाय। कामनैकतानहृद्दुरापते नमः शिवाय। श्री शिवमानसपूजा। रत्नैः कल्पितमासनं हिमजलैः स्नानं च दिव्याम्बरं नानारत्नविभूषितं मृगमदा मोदाङ्कितं चन्दनं जाति चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे च पशुपते हृत्कल्पितं गृह्यताम्। सौवर्णेन वरत्नखण्डरचिते पात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं शाखानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु। छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभेरिमृदङ्गकाहलकला गीतं च नृत्यं। नित्यं तथा। साष्टाङ्गं प्रणति स्फुतिर्च विधा ह्येतत् समस्त मया सङ्कल्पेन समर्पितं तव विभो पूजां गृहाण प्रभो। आत्मा त्वं गिरिजामति सहचराः प्राणाशरीरं गृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः संचार पदयो प्रदक्षिणविधिः स्तोत्राणि सर्वां गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम्। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं विहितमविहितं वा सर्वमेतत् क्षमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो। जय जय करुणाब्धे श्रीमहादेव शम्भो। जय जय करुणाब्धे श्रीमहादेव शम्भो। इति श्रीमत्शङ्कराचार्यविरचितं श्रीशिवमानसपूजां स्तोत्रम्। निर्वाणशतकम्। मनोबुद्ध्यहङ्कारचित्तानि नाहं न च श्रोतजिह्वे न च घ्राणनेत्रे न च व्योमभूमे न तेजो न वायु चिदानन्दरूप शिवोऽहं शिवोऽहं चिदानन्दरूप शिवोऽहं शिवोऽहं चिदानन्दरूप शिवोऽहं शिवोऽहं न च प्राणसंज्ञो न वै पञ्चवायु न वा सप्तधातुर्न वा पञ्चकोश न वाक्पाणिपादौ न चोपस्थपायु चिदानन्दरूप शिवोऽहं शिवोऽहं चिदानन्दरूप शिवोऽहं शिवोऽहं चिदानन्दरूप शिवोऽहं शिवोऽहं न मे द्वेषरागौ न मे लोभमोहौ न मे वै मधो नैव मात्सर्यभावः न धर्मो न चार्थो न कामो न मोक्षः चिदानन्दरूप शिवोऽहं शिवोऽहं चिदानन्दरूप शिवोऽहं शिवोऽहं चिदानन्दरूप शिवोऽहं शिवोऽहं न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न तीर्थं न वेदा न यज्ञः अहं भोजनं नैव भोज्यं न भोक्ता चिदानन्दरूप शिवोऽहं शिवोऽहं चिदानन्दरूप शिवोऽहं शिवोऽहं चिदानन्दरूप शिवोऽहं शिवोऽहं न मे मृत्युशङ्का न मे जातिभेदः पिता नैव मे नैव माता न जन्म न बन्धुर्न मित्रं गुरुर्नैव शिष्यः चिदानन्दरूप शिवोऽहं शिवोऽहं चिदानन्दरूप शिवोऽहं शिवोऽहं चिदानन्दरूप शिवोऽहं शिवोऽहं अहं निर्विकल्पो निराकाररूपो। विभुत्वात् सर्वत्र सर्वेन्द्रियाणां न च सङ्गतं नैव मुक्तिर्न मेया चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं। ఈ వీడియో కనుక మీకు నచ్చినట్లయితే కనుక లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి. మీ లైక్స్ మాకు చాలా ఇంపార్టెంట్ అండి. మీరందరూ కూడా లైక్ చేస్తున్నారు. ధన్యవాదాలు. ఉంటాను.